राजधान्यां दिल्ली महानगरे यमुनानद्याः जलस्तरः अपचीयमानः। उपराज्यपालः विनयकुमार सक्सेनाः जलप्लवप्रभावितानां क्षेत्राणां निरीक्षणम् अकरोत्। मुख्यमन्त्रिणा वित्तीयसाहाय्यस्य कृतम् उद्घोषणं। जलप्लवदुष्प्रभावितक्षेत्रेषु तावत् दिनद्वयं यावत् विद्यालयाः पुनः पिनद्धाः। असमस्य अरुणाचलप्रदेशस्य च अनेकक्षेत्रेषु ब्रह्मपुत्रस्य जलस्तरे अधिकवृद्धिः। उत्तराखण्डे अतिवृष्ट्या भूस्खलनं। हरिद्वारे तावत् सञ्चेतना। ऋतुविज्ञानविभागेन ओडिशा राज्ये अपि प्रबलवृष्टेः सम्भावना व्यक्ता। G20 इत्येतस्य भारतीयाध्यक्षताक्रमे सदस्यदेशानां वित्तमन्त्रिणाम् अथ केन्द्रीयाधिकोषाणाम् अधिशासकानां च तृतीयमुपवेशनमद्य प्रभृति। निर्मला सीतारामणवर्या डॉक्टर शशिकान्त दासः च दिवसद्वयीयसमुपवेशनस्य एतस्य संयुक्तरूपेण अध्यक्षतां करिष्यतः। केन्द्रीय गृह सहकारिता मंत्री अमित शाह अद्य नवदिल्ल्यां मादकद्रव्याणां निषिद्धानयनम् अथ राष्ट्रिय सुरक्षा इत्येतयोः विषययोः समाश्रितस्य क्षेत्रीय सम्मेलनस्य अध्यक्षतां करिष्यति। सम्मेलने प्रभूतसंख्यायां मादकद्रव्याणि करिष्यन्ते विनष्टानि। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य बैंकॉक नगर्यां बिम्स्टेक इति समूहस्य विदेशमन्त्रिणाम् उपवेशने भविष्यति सम्मिलितः। बिम्स्टेक इत्यस्य कार्यसूचीं संघटनं च दृढीकर्तुं चर्चिष्यन्ते तत्र विविधाः उपायाः। अथ क्रीडावार्तासु जगतः प्रथमक्रमाङ्कासीनः क्रीडकः कार्लोस एल्कारेज इत्येषः ऑल इंग्लैंड क्लब इत्यत्र नोवाक जोकोविच इत्येतस्य सुदीर्घसाम्राज्यं समाप्य प्रथमवारं सुप्रतिष्ठितां विम्बल्डन् प्रतियोगितां विजितवान्। अभिवादे अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। राजधान्यां दिल्ली महानगरे यमुनानद्याः जलस्तरः अपचीयमानः अस्ति। यद्यपि अधुना यावत् जलस्तरः संकटचिह्नात् ऊर्ध्वमस्ति, परं शीघ्रमेव तत्र जलस्तरापचितेः सम्भावना अस्ति। राष्ट्रियापत्प्रतीकारबलेन दिल्ल्यां जलप्लवप्रभावितेषु जनपदेषु सहायतायै 17 दलानि नियोजितानि सन्ति। अधुना यावत् आहत्य 6,1600 जनाः संरक्षिताः सन्ति। एतदतिरिच्य राष्ट्रियापत् प्रतीकारबलेन 7,000 जनाः 900 च पशवः अपि सुरक्षितस्थाने प्रापिताः सन्ति। उपराज्यपालः विनयकुमारः सक्सेनाः जलप्लवप्रभावितानां क्षेत्राणां निरीक्षणम् अकरोत्। मुख्यमन्त्री अरविन्द केजरीवालः अपि जलप्लवप्रभाविताय प्रत्येकं परिवाराय 10,000 रूप्यकाणि दातुम् उद्घोषितवान्। G20 इत्येतस्य भारतीयाध्यक्षताक्रमे सदस्यदेशानां वित्तमन्त्रिणाम् अथ केन्द्रीयाधिकोषाणाम् अधिशासकानां च तृतीयमुपवेशनम् अद्य प्रभृति गान्धीनगरे आयोज्यमानं स्यात्। वित्तमन्त्रिपदासीना निर्मला सीतारामणवर्या, भारतीय रिजर्व बैंक इत्येतस्य अधिशासकः डॉक्टर शशिकान्त दासः च दिवसद्वयीयसमुपवेशनस्य एतस्य संयुक्तरूपेण अध्यक्षतां करिष्यतः। अत्र समुपवेशने वैश्विकार्थव्यवस्था अथ वैश्विकं स्वास्थ्यं, सततवित्तसंरचना, अन्ताराष्ट्रियं कराधानं, वित्तीय समावेशनम् इत्येतादृशेषु विषयेषु 5 सत्राणि आयोजयिष्यन्ते। समुपवेशने एतस्मिन् आहत्य 500 प्रतिनिधयः प्रतिभागितां कुर्वन्ति इति विशेषः। जुलै मासस्य 29 दिनाङ्के तावत् सर्वे प्रतिनिधयः अहमदाबाद, पाटन, मोढेरा इत्येतानि स्थलानि यावत् अथ केवडिया स्थितं स्टैच्यू ऑफ यूनिटी इत्येतत् स्थलं यावत् अपि निश्च्यन्ते।
केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः अद्य नवदिल्ल्यां मादकद्रव्याणां निषिद्धानयनम् अथ राष्ट्रिय सुरक्षा इत्येतयोः विषययोः समाश्रितस्य क्षेत्रीयसम्मेलनस्य अध्यक्षतां करिष्यति। सम्मेलनावधौ 16,400 कोटिरूप्यकाणां 44,अधिकैकलक्ष किलोग्राम् इत्यतः अधिकभारान्वितानि निषिद्ध मादकद्रव्याणि नष्टानि करिष्यन्ते। एते मादकपदार्थाः NCV अर्थात् मादकद्रव्य नियन्त्रणाभिकरणेन सर्वराज्यानां मादकद्रव्यनिरोधककार्यबलानां कृते समन्वयपुरस्सरम् अन्वीक्षणे अवाप्ताः आसन्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे प्रशासनेन भारतं मदमुक्तं कर्तुं मादकद्रव्याणि प्रति सर्वथा निषेधनीतिः स्वीकृता अस्ति। थाईलैंड यात्रावसरे विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य बैंकॉक नगर्यां बिम्स्टेक इति समूहस्य विदेशमन्त्रिणाम् उपवेशने सम्मिलितः भविष्यति। बिम्स्टेक इति समूहः कश्चन आर्थिकः प्रविधिसंवलितः च प्रकल्पः अस्ति, यः विविधानाम् आयामानां सहयोगाय बंगालखात्या सम्बद्धान् देशान् एकत्र आनयति। उपवेशने बिम्स्टेक इत्यस्य कार्यसूचीं संघटनं च दृढीकर्तुं विविधाः उपायाः चर्चिष्यन्ते। इतः पूर्वं भारतम् अथ मेकांग गंगा सहयोग इत्येतस्मिन् सहभागकर्तृभ्यः देशेभ्यः आर्थिक सहयोगाय व्यापार परिषदः निर्माणार्थं निर्णयः स्वीकृतः। डॉक्टर एस जयशंकरः लावोस देशस्य विदेशमन्त्रिणा सालेमक्से कोमासेत् इत्येतेन सह 12 मेकांग गंगा सहयोगोपवेशने एतं निर्णयम् अभिस्वीकृतवान्। भारत मंगोलिया देशयोः मध्ये संयुक्त सैन्याभ्यासस्य ऐषमः नोमैडिक एलिफेंट इत्यस्य आयोजनं मंगोलिया राजधान्याम् उलान बाटर इत्यत्र आरभ्यमाणः अस्ति। ध्यातव्यमस्ति यत् संयुक्त सैन्याभ्यासस्य एतस्य साम्प्रतिकं संस्करणं 15 संख्याकं भविष्यति। जुलाई मासान्तं यावत् जायमाने सैन्याभ्यासे मंगोलिया सशस्त्रबल समूहस्य 84 संख्याकाः सैनिकाः जम्मू कश्मीर लाइट इन्फेंट्री रेजिमेंट इत्यस्य च भारतीय सैनिकाः अपि भागं भजिष्यन्ति। तावत् एतस्य सैन्याभ्यासस्य उद्देश्यं समुचित सैन्य सम्बन्ध संवर्धनं, सर्वोत्तम सैन्य प्रथानां परस्परम् आदानप्रदानम् अथ समग्रतः मैत्री सुदृढीकरणम् इति अस्ति। संयुक्त राष्ट्राधिदेशानुसारेण सैन्याभ्यासस्य एतस्य प्राथमिकम् उद्देश्यं पर्वतीय क्षेत्रेषु आतङ्कपरे कार्यजाते अवरोधोत्पादनम् अस्ति। ध्यातव्यम् अस्ति यत् नोमैडिक एलिफेंट इत्येतन्नाम संयुक्त सैन्याभ्यासः प्रतिवर्षं भारत मंगोलिया देशाभ्यां समायोज्यते इति। केन्द्रीय सूचना प्रसारण मंत्री अथ युव खेल प्रकरण मंत्री च अनुराग सिंह ठाकुरः 4 दिवसीये हिमाचल प्रदेश प्रवासे अस्ति। केन्द्रीय मंत्री प्रवासावधौ घुमारवीम उपमण्डलान्तर्गते दधोल स्थले अतिवृष्ट्या प्रभावितां गोशालां प्राप्तवान् अथ च आपदा प्रभावित क्षेत्राणां निरीक्षणम् अपि कृतवान्। तत्रैव केन्द्रीय मंत्री अनुराग ठाकुरः उक्तवान् यत् हिमाचल प्रदेशे आगतायाः आपदायाः निवर्तनाय केन्द्र प्रशासनं सर्वथा सहायतां कुर्वदस्ति इति। तत्रैव केन्द्रीय मंत्री अनुराग ठाकुरः दिल्ल्याः मुख्यमन्त्रिणम् अरविन्द केजरीवालं लक्ष्यीकृत्य उक्तवान् यत् दिल्ल्याः मुख्यमन्त्री सर्वदा स्वदायित्वेभ्यः पलायितः दृश्यते अथ च दिल्ली प्रशासनस्य नववर्षीयः तदीयः कार्यकालः तस्य विफलताः एव द्योतयति। राजनीतिक दल एक ऐसा आया है जो कोई जिम्मेदारी लेने की शुरुआत नहीं कर। कोविड के समय ऑक्सीजन ना मिले तो दिल्ली के मुख्यमंत्री आम आदमी पार्टी के नेता एक दूसरों पर ठीकरा फोड़ते हैं। अगर पानी की कमी हो तो दूसरों पर ठीकरा फोड़ते हैं। अगर प्रदूषण फैले तो दूसरे राज्यों पर ठीकरा फोड़ते हैं। अगर अब बारिशों में पानी भर गया तो उस पे अपनी नाकामी को छिपाने के लिए तब दूसरों पर ठीकरा फोड़ते हैं। ये आम आदमी पार्टी के नेताओं ने जिम्मेदारी लेनी तो कभी सीखी नहीं। दिल्ली के मुख्यमंत्री 9 सालों में एक विभाग भी अपने पास लिया नहीं, एक फाइल भी साइन की नहीं और जिम्मेदारी दूसरों पर डाली।
राजस्थानस्य अशोक गहलोत प्रशासनं विरुध्य भाजपा इत्येतस्य दलस्य शङ्खनादः ह्यः प्रभृति सञ्जातः। दलाध्यक्षः जेपी नड्डा जयपुरे राजस्थानं न सहिष्यते इत्यभियानं विशालजनसभा सम्बोधनपुरस्सरं समारब्धवान्। तेन उक्तं यत् अत्र राजस्थाने अशोक गहलोत प्रशासनं सर्वथा एकपाक्षिकीं तुष्टीकरणपरां राजनीतिं सञ्चालयदस्ति इति। गहलोत की सरकार नहीं है, ये घर को लूटने वाली सरकार है जो आज राजस्थान में विद्यमान है। दिल्ली को पैसा भेजना, गरीबों के पॉकेट का हिस्सा मारना, सरेआम भ्रष्टाचार को प्रोत्साहित करना, भ्रष्टाचार के नए रिकॉर्ड बनाना, यह गहलोत सरकार का काम करने का चाल चरित्र है। इसको हमको समझना चाहिए। टेनिस क्रीडायां जगतः प्रथमक्रमाङ्कासीनः क्रीडकः कार्लोस एल्कारेस् इत्येषः ऑल इंग्लैंड क्लब इत्यत्र नोवाक जोकोविच इत्येतस्य सुदीर्घसाम्राज्यं समाप्य प्रथमवारं सुप्रतिष्ठितां विम्बल्डन् प्रतियोगितां विजितवान्। 20-वर्षदेशीयः कार्लोस इत्येषः सप्तधा विम्बल्डन् प्रतियोगितायाः विजेतारं नोवाक जोकोविच इत्येतं 5 स्तरान् यावत् प्रचलितायाम् अन्तिमायां निर्णायिकायां हि रोमाञ्चपूर्ण स्पर्धायां पराजितवान्। विम्बल्डन् प्रतियोगितायाः पुरुषैकलवर्गीये एतस्मिन् स्पर्धाविशेषे कार्लोस एल्कारेस् इत्येतेन नोवाक जोकोविच इत्येषः 1-6-7-6-1-3-6-6-4 इत्येतदङ्कान्तरालद्वारा पराजितः। एवं एल्कारेस् वयसः 21 वर्षतः पूर्वमेव अनेक प्रमुख चषक विजेतृक्रीडकेषु पञ्चमः क्रीडकः संवृत्तः। स्पेन् देशस्य चपल क्रीडकस्य एल्कारेस् इत्येतस्य एषः प्रथमः विम्बल्डन् विजयः, द्वितीयं च ग्रैंड स्लैम इत्येतत् स्वायत्तीकरणम् अस्ति। ध्यातव्यमस्ति यत् तेन वर्षद्वयपूर्वं US ओपन इत्येषः चषकविशेषः अपि विजितः आसीत्। भारतस्य लक्ष्यवेधकः पृथ्वीराजः रविवासरे इटलीदेशे प्रवर्तमाने ISSF शॉटगन विश्वचषके पुरुषाणां ट्रैप इत्यस्यां स्पर्धायां कांस्यपदकं विजितवान्। एतस्यां प्रतियोगितायां पृथ्वीराजस्य कांस्यपदकं भारतस्य एकमात्रं पदकम् अस्ति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।